अथ षोडशोऽध्यायः राजोवाच उक्तस्त्वया भूमण्डलायामविशेषो यावदादित्यस्तपति यत्र चासो ज्योतिषां घनैश्चन्द्रमा वा स दृश्यते तत्रापि प्रियव्रतरथ चरणपरिकातैः सप्तभिः सप्तसिन्धवुपकृप्ता यतये तस्या सप्तद्वीपविशेषविक् विकल्पस्त्वया भगवन् खलु सूचित एतदेवाखिलमहं मानतो लक्षणतश्च सर्वम् विजिज्ञासामि भगवतो गुणमये स्थूलरूप आवेशितं मनो यगुणेऽपि सूक्ष्मतम आत्मज्योतिषि परे ब्रह्मणि भगवति वासुदेवाक्ये क्षममावेशितुं तदुहैतद्गुरोर् हस्य नो वर्णयितुमिति ऋषिर्वच न वै माया गुणविभूते काष्ठा मनसा वचसा वचसाभाधिगन्तुमलं विबुधायुषापि प्राधान्येनैव भूगोलकविशेषं नामरूपमाणलक्षणतो व्याख्यास्यामः यो वायं द्विपकवलयकमलकोशाभ्यन्तरकोशो नियुतयोजनविशालः समवर्तुलो यथा पुष्कर यस्मिन्नवर्षाणि नव नवयोजनसहस्रायामान्यष्टभिर्मर्यादायेभिः सुविभक्तानि भवन्ति येषा मध्ये यीलावृतं ये नामाभ्यन्तरवर्षं यस्य नाभ्यामवस्थितः सर्वतः सौहर्णकुलगिरिराजो मेरोद्वीपाय मसमुन्नाह कर्णिका कुवलयकमलस्य मूर्धनि द्वात्रिंशत्सहस्रयोजनवितथो मूले षोडशसहस्रं तावतान्तर्भूम्यां प्रविष्टः उत्तरोत्तरेणेलावृतं नीलश्वेतशृङ्गवाणीति त्रयो रम्यकहिरण्यमयकुरूणां वर्षाणामर्यादाघिरयप्राघायथा उभयथ क्षारोदावधयो द्विसहस्रपृथवयेकैकश पूर्वस्मात् पूर्वस्मादुत्तरवुत्तरो पूर्वस्माद दशांशाधिक्कांशेन धैर्य ह्रसन्ति एवं दक्षिणे नीलावृतं विशधो हेमकूटो हिमालय इति प्रागायता यथा नीलादयो युत योजनोत्सेधा हरिवर्षक्यं पुरुषभारतानां यथासङ्ख्यम् तथैवेलावृतमपरेण पूर्वेण च माल्यवद्गन्धमाधनावाणीलनिषधायतो द्विसहस्रं पप्रतकेतुमालभद्राश्वयो सीमानं विदधाते मन्दरो मेरुमन्दरस्वपार्श्व मुदयित्ययुत यजनविस्तारोन्नाः मेरोश्चतुर्दिशमवष्टभर्हिरय उपकृप्ताः चतुर्श्वेतेषोचोतजम्भुकदम्बन्य क्रोधाश्चत्वार पादपप्रभरापर्वतक्येतव इवाधिसहस्रयोजनोन्नास्तावत्विटपविततयः शतयोजनपरिणाः ह्रदाश्चत्वारपयो मद्विषु विक्षुरसमृष्टजलायदुपस्पर्शिन उपदेवगणायोगैश्वर्याणि स्वाभाविकानि भरतर्षभ धारयन्ति देवोद्यानानि च भवन्ति चत्वारिनन्दनं चैत्ररथं सर्वतो भत्रमिते। एष्वमरपरिवृढा ललामयूतपतय ला ला उपदेवगणैरुपगीयमानमहिमान् किल विहरन्ते मन्दरोत्सङ्ग एकादशशतयोजनोत्तुङ्गदेवच्योत शिरसो गिरीशिखरस्थ ्यमृतकल्पाणि पतन्ति तेषां विशीर्यमाणानामतिमधुरसुरभिसुगन्धि बहुलारुणरसो देनारुणोदानाम पतन्ति धीमन्दरगिरिशिखराणि निपतन्ति ओर्वेणेलावृतमुप प्लावयति पुण्यजनवधूणामवय पुण्यजनवधूणामवयवस्पर्शसुगन्धवातो दशयोजनं समन्तादनुवासयति एवं जम्भुफलानामत्युच्च च निपातविशेर्णानामनस्तिप्रायाणा भा कायनिभाणां रसेन जम्भूनामन शिखराधयुतयोजनाधवनितले निपतन्ति दक्षिणे नात्मानं यावधिलावृतमुपस्यन्दयते वधुभयोरपि रोधसौर्या मृत्तिका तद्रसेनानुविद्यमाना वायुवर्कसंयोगविपाकेन सदा मरलोकाभरणं जाम्बूनदं नाम सुवर्णं भवति यदोहवाभ विबुधाधयः सह युवतेभिर्मुकुटकटककटिसूत्राद्याभरणरूपेण खलु धारयन्ते यस्त्वमहाकथम्बस्वपार्श्वनिरूढो यास्तस्य कोटरेभ्योऽभिनिःसृताः पञ्चायामपरिणाः पञ्चमधुधारासु पार्श्व शिखरात् पतन्त्योऽपरेणात्मानमिलावतमनुमोदयन्ते या ह्युपयुञ्जानामुखनिर्वासितो वायुः समन्ताच्चतयोजन मनुवासयते एवं कुमुदनिरूढो य शतवल्षो नामवटस्तस्य स्कन्धेभ्यो नीचेनापयोधति मधुधृत मधुधृतगुढान्नाद्यम्बरशय्यासनाभरणाधयः सर्व एव कामधुघानकुमुदाग्रात्पतन्तस्तमुत्तरेणेलावृतमुपयोजयन्ते यानुपश् पजुषाणानां न कदाचिदपि प्रजानां परामयमृत् वर्ण्योपस गादयस्तापविशेषा भवन्ति यावज्जीवं सुखं निरतिशयमेव करङ्गकुररकुशुम्भवै धर्षिणीवासक पिलशङ्खवैधूर्यजारुधीहंसर्षभनाघकालञ्जरनारदादयो विंशतिगिरयो मेरो कर्णिकाया इव केसरभूता मूलदेशे परित उपकृप्ताः झठरदेवकूटौ मेरुं सहस्रमुदगायतो द्विसहस्रं पृथुत्तुङ्गो भवतः एवमपरेण पवनपारियात्रो दक्षिणेन कैलासकरवीरो प्राघायतावेवमुत् रतस्त्रे शृङ्गमकरावष्टभिरेतैः परिस्रुतोऽग्निरिवपरितश्चकास्ति काञ्चन गिरिहे मेरोर्मूर्धनि भगवतात्मयो उपक उपक्लृप्ताम् परिमयुतयोजनसाहस्रीं सम चतुरस्रां शातकौम्भीं वदन्ति तामनुपरितो लोकपालानामष्टानां यथा दिशं यथा रूपं तुरीयमानेन पुरोष्टावुपृप्ताः इतिमद्भागवती महापुराणे पारमहस्यां संहितायां पंचमस्कंधे भुवनकोशवर्णन नाम षोडशोऽध्यायः